दशकं 57 प्रलम्बासुरवधः। रामसखक्वापि दिने कामद भगवन् गतो भवान् विपिनं सूनुभिरपि गोपानां धेनुभिरभिसंवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैः बाण्डीरकम् आगमो वटं क्रीडन् तावत्तावकनिधनस्पृहयालुः गोपमूर्तिरदयालुः दैत्यप्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यविजानन्निव तेन समं निबद्धसौहार्दः वटनिकटे पटुपशुपव्याबद्धं द्वन्द्वयुद्धम् आरब्धाः गोपान् विभज्य तन्वन् सङ्गं बलभद्रकं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगतम् अन्वमन्यता भगवन् कल्पितविजेतृवहने समरे परयूथगं स्वदयिततरं श्रीदामानमदत्ताः पराजितो भक्तदासतां प्रतयन् एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमानेषु रामविजितप्रलम्बो जहार तं दूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यस्वरूपमागात् यद्रूपात् स हि बलोऽपि चकितोऽभूत् उच्चतया दैत्यतनोः त्वन्मुखम् आलोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषदुष्टं सपदि पिष्टवानेनं हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेवमारचयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशान् श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।